ध्यायं प्रथमा गणपति सर्वलोकैकनाथनं नानाविद्यानिधानं तृतयगुणयुतं त्रख्यनेत्रादिनेत्रं पाशाय विद्यकुशायमश्च वरधनु भरगीनधीरयक्तं त्रिशूलं भक्तानां कामदं तं गिरिवरतनुज प्राणनाथं महेशं दिव्यकुण्डलं हारमोजलमस्तकोजललोलितं गाढकुन्तलनेत्रमोजलचन्द्रशीतलभाषितं हस्तनिर्मलदण्डत्रिशूला भाले कोमलशोभितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बह्निकर्पूररूप भास्करपादेनूपुरगर्जितं चन्द्रभास्करकान्तिप्रभाकरकर्मकेश्वरसूचितं भूतगोचरसिंहसार्धुल प्रेतभूषणभूषितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचननन्दिकाहलशेषभूषणभूषितं भस्मलेपनचर्मधारणसृष्टिधारणप्राचितं पन्थाननकाममर्दनयोगसाधनसाधितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। देवकिन्नरदेवगोचरभूधराहरभूषितम् आदिगोचरजह्नाविवरमन्त्रसाधनसाधितं त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। ध्यायं प्रथमा गणपति सर्वलोकैकनाथनं नानाविद्यानिधानं तृतयगुणयुतं त्रख्यनेत्रादिनेत्रं पाशाय विद्यकुशायमश्च वरधनु भरगीनधीरयक्तं त्रिशूलं भक्तानां कामदं तं गिरिवरतनुज प्राणनाथं महेशं दिव्यकुण्डलं हारमोजलमस्तकोजललोलितं गाढकुन्तलनेत्रमोजलचन्द्रशीतलभाषितं हस्तनिर्मलदण्डत्रिशूला भाले कोमलशोभितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बह्निकर्पूररूप भास्करपादेनूपुरगर्जितं चन्द्रभास्करकान्तिप्रभाकरकर्मकेश्वरसूचितं भूतगोचरसिंहसार्धुल प्रेतभूषणभूषितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचननन्दिकाहलशेषभूषणभूषितं भस्मलेपनचर्मधारणसृष्टिधारणप्राचितं पन्थाननकाममर्दनयोगसाधनसाधितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। देवकिन्नरदेवगोचरभूधराहरभूषितम् आदिगोचरजह्नाविवरमन्त्रसाधनसाधितं त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। ध्यायं प्रथमा गणपति सर्वलोकैकनाथनं नानाविद्यानिधानं तृतयगुणयुतं। दिव्यगुणयुतं त्रख्यनेत्रादिनेत्रम्। पाशाय वित्यकुशायमश्च वरधनु भर्गीनधीरयक्तं त्रिशूलं। भक्तानां कामदं तं गिरिवरतनुज प्राणनाथं महेशं। दिव्यकुण्डलं हारमोजलमस्तकोजललोलितं। गाढकुन्तलनेत्रमोजलचन्द्रशीतलभाषितम्। हस्तनिर्मलदण्डत्रिशूला भाले कोमलशोभितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बह्निकर्पूररूप भास्करपादेनूपुरगर्जितं। चन्द्रभास्करकान्तिप्रभाकरकर्मकेश्वरसूचितं। भूतगोचरसिंहसार्धुल प्रेतभूषणभूषितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचननन्दिकाहलशेषभूषणभूषितं। भस्मलेपनचर्मधारणसृष्टिधारणप्राचितं। पन्थाननकाममर्दनयोगसाधनसाधितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। देवकिन्नरदेवगोचरभूधराहरभूषितम्। आदिगोचरजह्नाविवरमन्त्रसाधनसाधितं। त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। ध्यायं प्रथमा गणपति सर्वलोकैकनाथनं। नानाविद्यानिधानं तृतयगुणयुतं त्रख्यनेत्रादिनेत्रम्। पाशाय वित्यकुशायमश्च वरधनु भर्गीनधीरयक्तं त्रिशूलं। भक्तानां कामदं तं गिरिवरतनुज प्राणनाथं महेशं। दिव्यकुण्डलं हारमोजलमस्तकोजललोलितं। गाढकुन्तलनेत्रमोजलचन्द्रशीतलभाषितं। हस्तनिर्मलदण्डत्रिशूला भाले कोमलशोभितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बह्निकर्पूररूप भास्करपादेनूपुरगर्जितं। चन्द्रभास्करकान्तिप्रभाकरकर्मकेश्वरसूचितं। भूतगोचरसिंहसार्धुल प्रेतभूषणभूषितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचननन्दिकाहलशेषभूषणभूषितं। भस्मलेपनचर्मधारणसृष्टिधारणप्राचितं। पन्थाननकाममर्दनयोगसाधनसाधितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। देवकिन्नरदेवगोचरभूधराहरभूषितम्। आदिगोचरजह्नाविवरमन्त्रसाधनसाधितं। त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। ध्यायं प्रथमा गणपति सर्वलोकैकनाथनं। नानाविद्यानिधानं तृतयगुणयुतं त्रख्यनेत्रादिनेत्रम्। पाशाय वित्यकुशायमश्च वरधनु भर्गीनधीरयक्तं त्रिशूलम्। भक्तानां कामदं तं गिरिवरतनुज प्राणनाथं महेशं। दिव्यकुण्डलं हारमोजलमस्तकोजललोलितं गाढकुन्तलनेत्रमोजलचन्द्रशीतलभाषितं हस्तनिर्मलदण्डत्रिशूला भाले कोमलशोभितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बह्निकर्पूररूप भास्करपादेनूपुरगर्जितं चन्द्रभास्करकान्तिप्रभाकरकर्मकेश्वरसूचितं भूतगोचरसिंहसार्धुल प्रेतभूषणभूषितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचननन्दिकाहलशेषभूषणभूषितं भस्मलेपनचर्मधारणसृष्टिधारणप्राचितं पन्थाननकाममर्दनयोगसाधनसाधितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। देवकिन्नरदेवगोचरभूधराहरभूषितम् आदिगोचरजह्नाविवरमन्त्रसाधनसाधितं त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। ध्यायं प्रथमा गणपति सर्वलोकैकनाथनं नानाविद्यानिधानं तृतयगुणयुतं त्रख्यनेत्रादिनेत्रं पाशाय वित्यकुशायमश्च वरधनु भरगीनधीरयक्तं त्रिशूलं। भक्तानां कामदं तं गिरिवरतनुज प्राणनाथं महेशं। दिव्यकुण्डलं हारमोजलमस्तकोजललोलितं गाढकुन्तलनेत्रमोजलचन्द्रशीतलभाषितं हस्तनिर्मलदण्डत्रिशूला भाले कोमलशोभितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बह्निकर्पूररूप भास्करपादेनूपुरगर्जितं चन्द्रभास्करकान्तिप्रभाकरकर्मकेश्वरसूचितं भूतगोचरसिंहसार्धुल प्रेतभूषणभूषितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचननन्दिकाहलशेषभूषणभूषितं भस्मलेपनचर्मधारणसृष्टिधारणप्राचितं पन्थाननकाममर्दनयोगसाधनसाधितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। देवकिन्नरदेवगोचरभूधराहरभूषितम् आदिगोचरजह्नाविवरमन्त्रसाधनसाधितं त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। ध्यायं प्रथमा गणपति सर्वलोकैकनाथनं नानाविद्यानिधानं तृतयगुणयुतं त्रख्यनेत्रादिनेत्रं पाशाय वित्यकुशायमश्च वरधनु भरगीनधीरयक्तं त्रिशूलं। भक्तानां कामदं तं गिरिवरतनुज प्राणनाथं महेशं। दिव्यकुण्डलं हारमोजलमस्तकोजललोलितं। गाढकुन्तलनेत्रमोजलचन्द्रशीतलभाषितम्। हस्तनिर्मलदण्डत्रिशूला भाले कोमलशोभितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बह्निकर्पूररूप भास्करपादेनूपुरगर्जितं। चन्द्रभास्करकान्तिप्रभाकरकर्मकेश्वरसूचितं। भूतगोचरसिंहसार्धुल प्रेतभूषणभूषितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचननन्दिकाहलशेषभूषणभूषितं। भस्मलेपनचर्मधारणसृष्टिधारणप्राचितं। पन्थाननकाममर्दनयोगसाधनसाधितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। देवकिन्नरदेवगोचरभूधराहरभूषितम्। आदिगोचरजह्नाविवरमन्त्रसाधनसाधितं। त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। ध्यायं प्रथमा गणपति सर्वलोकैकनाथनं। नानाविद्यानिधानं तृतयगुणयुतं त्रख्यनेत्रादिनेत्रं। पाशाय विद्यकुशायमश्च वरधनु भरगीनधीरयक्तं त्रिशूलं। भक्तानां कामदं तं गिरिवरतनुज प्राणनाथं महेशं। दिव्यकुण्डलं हारमोजलमस्तकोजललोलितं। गाढकुन्तलनेत्रमोजलचन्द्रशीतलभाषितं। हस्तनिर्मलदण्डत्रिशूला भाले कोमलशोभितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बह्निकर्पूररूप भास्करपादेनूपुरगर्जितं। चन्द्रभास्करकान्तिप्रभाकरकर्मकेश्वरसूचितं। भूतगोचरसिंहसार्धुल प्रेतभूषणभूषितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचननन्दिकाहलशेषभूषणभूषितं। भस्मलेपनचर्मधारणसृष्टिधारणप्राचितं। पन्थाननकाममर्दनयोगसाधनसाधितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। देवकिन्नरदेवगोचरभूधराहरभूषितम्। आदिगोचरजह्नाविवरमन्त्रसाधनसाधितं। त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। ध्यायं प्रथमा गणपति सर्वलोकैकनाथनं। नानाविद्यानिधानं तृतयगुणयुतं त्रख्यनेत्रादिनेत्रं। पाशाय विद्यकुशायमश्च वरधनु भरगीनधीरयक्तं त्रिशूलं। भक्तानां कामदं तं गिरिवरतनुज प्राणनाथं महेशं। दिव्यकुण्डलं हारमोजलमस्तकोजललोलितं। गाढकुन्तलनेत्रमोजलचन्द्रशीतलभाषितं। हस्तनिर्मलदण्डत्रिशूला भाले कोमलशोभितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। बह्नि कर्पूररूप भास्कर पादेनूपुरगर्जितं चन्द्रभास्कर कान्ति प्रभाकर कर्मकेश्वर सूचितं भूतगोचर सिंहसार्धुल प्रेतभूषणभूषितम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। पद्मलोचन नन्दिकाहलशेषभूषणभूषितं भस्मलेपनचर्मधारणसृष्टिधारणप्राचितं पन्थाननकाममर्दनयोगसाधनसाधितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। देवकिन्नर देवगोचर भूधराहरभूषितम् आदिगोचर जाह्नवीवरमन्त्रसाधनसाधितं त्राहि मां शिव त्राहि मां शिव त्राहि मां हर भाषितं। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्। हे शिवापति पार्वतीपति त्राहि मां भवसागरम्।